വളരി സ്ന്ദനം അവതരിപ്പിക്കുന്ന ഏഴാമത് നാരായണീയോത്സവത്തിലേക്ക് എല്ലാവർക്കും സ്വാഗതം ഗജാനനം ഗജഹാനം കവിത്തൂസം ഉമാകാശണം നമാമി വിഘ്നേശ്വര പാദപങ്കജം ഓ നമോ ഭഗവദേ വാസുദേവായ ഓ നമോ कृष्णाय वासुदेवाय नन्दनाय च नन्दगोपकुमाराय गोविन्दाय नमो नमः सान्द्रानन्तावबोधात्मकमनुपमिदम् कालदेशावधिभ्याम् निर्मुक्तम् नित्यमुक्तम् निगमशत सहस्रेण निर्भास्यमानम् अस्पष्टम् दृष्टमात्रे पुनरुपुरुषार्थात्मकम् ब्रह्मतत्त्वम् तावद्वादि साक्षात् गुरुभवनपुरेहम् भाग्यम् जनानम् ശ്രീമന് നാരായണീയം ദശകം പത്തൊൻപത് പ്രജേതസുകളുടെ കഥുധർമ്മർ നാമസുസുദീജന पितुः सि सृक्षा निरतस्य शासनात् भवत्तवस्याभिरदशापिदे पयोनिधिं पश्चिममेत्य तत्तडे सरोवरं सन्तवृशुर्मनोकरं तदा भवत्तीर्थमिदं समागतो भवो भवल्सेवकदर्शनादृदा प्रकाशमासाद्य पुरप्रजेदसा मुपादिशत् भक्ततमस्तवस्तवम् स्तवं जबन्धस्तमीजलान्धरे भवन्ध से विशदायुतं समा भवल् सुखसोदर सोदमिशियान् बभूवकारो ध्रुवन्यशीघ्रता तपोभिरेषा मदिमात्रवर्द्यभिः स यज्ञ हिंसा निरतोऽपि पाविदा पितापि तेषा गृहयाद नारदा प्रदर्शितात्मा भवदात्मदाययौ कृपाबलेनैव पुरप्रजेतसां प्रकाशमाघपदगेन्द्रवाकना विराजिचक्रादिवरायुदांशुभिर्भुजाभिरिष्टाभिरुदञ्जिदद्युदीर् प्रजेदशान्तावदया जदामपि त्वमेव कारुण्यभराध्वरानदा भवन्ति चिन्ताभि शिवाय देहिना भवत्वसौरुद्रनुदिश्च कामदा कान्तां तनया महिरुगां तयालमन्द्वन् दश

अवाप्यदक्षञ्ज सुकृतान्द्वरा प्रजेद सो नारदलब्दयादिया अवा पुरानन्दपदं ददाविदा सोमीशवादालय नाद माम् अवा पुरानन्दपदं ददाविदा स्वमिशवादालय नाद माम् सर्वत्र गोविन्दनाम सङ्कीर्तनम् गोविन्द गोविन्द